ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पद नः शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अथ दुर्गा सूक्तम्। ॐ जातवेदसे सुनवामसो ममराति यतो निदहति वेदः स नः परषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुदरसि दरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुला न उर्वी पपातोकायतनया यशय्योः विश्वानि नो दुर्गा जातवेदस्यन्धुर्ननाव दुरितादिपर्षि अग्ने अत्रिवन्मनसा गृहाणोऽस्माकं बोध्यविता तनूनाम् रुदनाजितगुं सहमानमुग्रमग्निगुं नोवेव परमात्सदस्तात् स नः परषदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः प्रज्ञोषिकमीभ्यो अध्वरेषु सनाश्च होदानव्यश्च सत्सि स्वाञ्चाग्ने तनुवन्ति प्रयस्व स्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजोणषट्टम् तवेद्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवी लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। जय भवानी। जय भवानी।